शि वेद मंत्र नमस्ते नमस्ते विभो विश्व विश्वमूर्ते नमस्ते नमस्ते न्दमूर्ते नमस्ते नमस्ते तपोयो गम्य नमस्ते नमस्ते श्रुतिज्ञानगम्य बौद्धमन्त्र न रे नम् जपू जी एक ओंकार सतना करता पूरक निर्भव निर्भय अकाल मूर्त अर्जुन शिभान गुरु प्रसाद जप आदि सच जुगादि सच है भी सच नानक कोसी भी सच कुरान से प्रार्थना हम मनह हाउज़ुबिलीम बिश्मिल्लामान रहीम अलहमदिल्ल रबिलमिन ए रहमान रहीम मालिक यउमद्दीन इिया का नाबुदो व्याया का नीम यदिनमुस्तकीिम सरातलनामताल मकतूब आहीम हामी आम बिश्मा रहीम कुलौल्लाद लम यलिद वलम यलुत वलम उफुवन अहद अर्थात पहले ही पहल नाम लेता हूँ अल्लाह का जो नियाहत रहम वाला मेहरबान है हर तरह की श्रुति भगवान के ही योग्य है वह सारे विश्व का पालने पोसने वाला और उद्धारक परम कृपाणु परम दयालु है चुकौदी के दिन का वही मालिक है पाप पुण्य का फल देने का वक्त उसी के आधीन है हम तुम्हारी ही आराधना करते हैं और तुम्हारी ही मदद मांगते हैं ले चलो हमको सीधी रा उन लोगों की राह जिन पर तुम्हारी कृपा प्रसाद उतरा है उनके रास्ते कभी नहीं जिन पर तुम्हारी अप्रसन्नता हुई है या जो मार्ग भूले हुए हैं तथा क्षत्रिं चाय हूराय आयं त्रेकोप्यौ दधमास्तारें अशैं बहु वहिष्ठमस्ति उस्ता अस्ति उस्ता मयि अदशाय वहिस्ताय अशें मज्जा आत्मयि वहिष्ठा सर्वाश्चा शौतना च ववचा तातु अहु मनङ्गः अशाचायिषुदें सतुतो खष्माका खशत्रा अहुरा फर्षें वस्ना हैत्यं दावो अहुं आयासा आया निमङ्गः पुस्तानुगथोरफेद्रया मैन्योष्मजदा पौरुं स्पेन्तया अशा विप्सेघ शयोत्ना वंग्योश कर्तुम या खश्ने विशा गेउथिया उरवाने यथा हुवे यो अतर तुर चतित छ वंग्योस दसामनिगो श्रत्रणम ग्युजमजाय शत्रिम चायहुराय येंद्र कुप्यौ अशेम बहुहिस्तमस्ति استاستی استم مے ید شے وہ ہستای اشم ینگے ہتا مے تی اسنی پیتم گا مز داو اور ویشا اشاتچا یانگہ منس چاتون سٹ تاوسہ یز مے دے اشم بہوے است مسی استی استم ید شے وہ ہستای اشم બાઇબલમાંથી વાંચન પણ મારી વાત સાંભળી રહેલા તમને હું કહું છું કે તમારા શત્રુઓ ઉપર પ્રેમ કરજો તમારો દ્વેષ કરે તેમનું ભલું કરજો તમને સાપ આપે તેમને દુવા દેજો તમારી નિંદા કરે તેમને માટે પ્રાર્થના કરજો કોઈ તારા એક ગાલ ઉપર તમાછો મારે તો તેને બીજો ગાલ પણ ધરજે કોઈ તારો ડગલો લઈ લે તો તારું પ્રેરણ પણ તેને લેવા દેજે જે કોઈ તારી પાસે માંગે તેને આપજે કોઈ તારું કંઈ લે તો પાછું માગીશ નહીં लोको तुम्हारी साथ है जे रीते वर्ते एम तमे इच्छता हो तेय रीते तमे पण टेमनी साथे वर्त जो तमारा ऊपर प्रेम राखे प्रेमना ऊपरज तमे प्रेम राखो एमा तमे सु पुण्य करियो पापियों सुद्धा पोता ऊपर प्रेम राखनार ऊपर પ્રેમ રાખે છે અને તમારું ભલું કરે તેમનું જ તમે ભલું કરો એમાં તમે શું પુણ્ય કર્યું એટલું તો પાપીઓ પણ કરે છે અને દેવોની પાસેથી પાછું મળવાની આશા હોય તેઓને જ તમે ઉછીનું આપો એમાં તમે શું પુણ્ય કર્યું પૂરેપૂરું પાછું મળવાનું હોય તો તો પાપીઓ પણ પાપીઓને ઉછીનું આપે છે પણ તમારે તો તમારા શત્રુઓ ઉપર પણ પ્રેમ રાખવાનો છે અને તેમનું ભલું કરવાનું છે અને પાછું મળવાની આશા રાખ્યા વગર ઉછીનું આપવાનું છે તો તમને મોટો બદલો મળશે અને તમે પરા ઈશ્વરના સંતાન થશો કારણ તે પોતે કૃતજ્ઞિઓ અને દુષ્ટો પ્રત્યે રહમ રાખે છે તમારા પિતા જેવા દયાળુ છે તેવા તમે પણ દયાળુ થજો આ પ્રભુની વાણી છે તે આપણનો આધાર છે આ મેન જૈન મંત્ર नमो हरिहन्ताणम् ॐ नमो सिद्धाणम् ॐ नमो आयर्याणम् ॐ नमो हुवज्रायाणम् ॐ नमो दुवे एषो पञ्चनमुक्कारो स्वपावपणासनो मङ्गलां च संवेशी पणं हवे मङ्गलम् हरि वास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जिथा माधकस्य प्रात स्मरा संस्फुरदात्मतत्त्वं सच्चित् सुखं परमहं सगति तुरीयम् यत्स्वप्नजागरसु सोप्तमवैति नित्यं तद्ब्रह्मणिष्कलमहम् च भूतसङ्गयामि मनसो वच सामगम्यम् वाचो विभन्ति निखिला यदनो ग्रहेण यन्नेति वचने निगमा वोचुस् तं देवदेवमजमाच्युत माहुद्रव्यम् प्रातर्नमामि तमसपरमार्कवर्णं पूर्णं सनातनपद पुरुषोत्तमाख्यं यस्मिन्निदं जगदशेषमशेषुजङ्गमैव प्रतिभाषितं वै समुद्रवसने देवी पर्वतस्थनमण्डले विष्णुपत्ने नमस्तुभ्यं पादस्पर्श समश् मेन्दुतुषारहारधवला या शुभ्रवस्रावृता या वीणा शङ्करा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिर्भिदेवै सदा वन्दिता सा मां पातु सरस्वती भगवती निशेष महाकाय सूर्यकोटि समप्रभ निर्विघ्न कुरु मे देव शुभ कार्य सुसरा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरा साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः शांतकारम भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं Roman. न त्वहं कामये राज्यं, न स्वर्गना पुनर्भवं कामये दुःखतप्तानां ना स्वस्ति प्रजाभ्य प्रजाव्यपरिपालयन्तां न्यायेन मार्गेण महिं महेश गोब्राह्मणेभ्य शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तो नमस्ते सते ते जगत्कारणाय नमस्ते चिते नमो नमोद्वैतत्त्वाय मुक्तिप्रदाय नमो ब्राह्मणे व्यापातायेक शरण्यमेक्यमेक जगत्पालक स्व्रकाश जगत्कर्तु पा प्रहरू क निश्चल निर्विकप भयानां भयं भीषणं भीषणानां गतिप्राणिनां पावनं पावनानां महोच्चैपदानां नियन्तृत्वमेकं परेषां परं रक्षणं रक्षणानां वयं त्वां स्वरामो वयं त्वां भजाम वयं त्वां जगत्साक्षीरूपं नमाम सदेकं निधानं निरालं वैशं भवाम्भोपि पोतं शरणं दयाम अहिंसा सत्यास्तेयब्रह्मचर्यसङ्गः शरीर भयवर्जन सर्वधर्म समानत्व स्वदेशी स्पर्श भावना विनम्र व्रत निष्ठा से ये कादश है i um I <laughs> wish वैष्णव जन तो नहीं कहिए वैष्णव